श्री श्रीहनुमा अष्टोत्तरशतनामालि हरिः ओं ॐ श्री आंजनेयाय नमः ॐ महावीराय नमः ॐ हनुमते नमः ॐ मारुतात्मजाय नमः ॐ तत्त्वज्ञानप्रदाय नमः ॐ सीतादेवीमुद्राप्रदायकाय नमः ॐ अशोकमणिकाक्षेत्रे नमः ॐ सर्वमायाविभञ्जनाय नमः ॐ सर्वबन्धविमोक्त्रे नमः ॐ रक्षो विध्वंसकारकाय नमः ॐ परविद्यापरिहाराय नमः ॐ परशौर्यविनाशनाय नमः ॐ परमन्त्रनिराकर्त्रे नमः ॐ परयन्त्रप्रभेदकाय नमः ॐ सर्वग्रहविनाशिने नमः ॐ कृते नमः ॐ सर्वदुःखहराय नमः ॐ सर्वलोकचारिणे नमः ॐ मनोजवाय नमः ॐ पारिजातृमूलस्थाय नमः ॐ सर्वमन्त्रस्वरूपवते नमः ॐ सर्वतन्त्रस्वरूपिणे नमः ॐ सर्वयन्त्रात्मकाय नमः ॐ कपीश्वराय नमः ॐ महाकायाय नमः ॐ सर्वरोगहराय नमः ॐ प्रभवे नमः ॐ बलसिद्धिकराय नमः ॐ सर्वविद्यासम्पत्पदायकाय नमः ॐ कपिसेनानायकाय नमः ॐ भविष्यशिक्षुराणनाय नमः ॐ कुमारब्रह्मचारिणे नमः ॐ रत्नकुण्डलदीप्तिमते नमः ॐ सञ्चलत्त्वारसन्नद्धलम्बमानसिकोज्ज्वलाय नमः ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः ॐ महाबलाक्रमाय नमः ॐ काराग्रविमोक्षे नमः ॐ शृङ्खलाभन्धमोचकाय नमः ॐ सागरोत्तारकाय नमः ॐ प्राज्ञाय नमः ॐ रामदूताय नमः ॐ प्रतापवते नमः ॐ वानराय नमः ॐ केसरीसुताय नमः ॐ सीताशोकनिवारकाय नमः ॐ अञ्जनागर्भसम्भूताय नमः ॐ बालार्कसतुसाननाय नमः ॐ विभीषणप्रियकराय नमः ॐ दशग्रीवकुलान्तकाय नमः ॐ लक्ष्मणप्राणदात्रे नमः ॐ वज्रकायाय नमः ॐ महाद्युतये नमः ॐ चिरञ्जीविने नमः ॐ रामभक्ताय नमः ॐ दैत्यकाय विघातकाय नमः ॐ अक्षहन्त्रे नमः ॐ काञ्चनाभाय नमः ॐ पञ्चवक्त्राय नमः ॐ महातपसे नमः ॐ लङ्किनीभञ्जनाय नमः ॐ श्रीमते नमः ॐ सिंहिकाप्राणभञ्जनाय नमः ॐ गन्धमातनशैलस्थाय नमः ॐ लङ्कापुरविदाहकाय नमः ॐ सुग्रीवसचिवाय नमः ॐ धीराय नमः ॐ सूराय नमः ॐ दैत्यकुलान्तकाय नमः ॐ सुराश्चिताय नमः ॐ महासेजसे नमः ॐ रामचूण्डामणिप्रदाय नमः ॐ कामरूपिणे नमः ॐ पिङ्गलाक्षाय नमः ॐ वार्तिमैनाकपूजिताय नमः ॐ कबडीकृतमार्ताण्डमण्डलाय नमः ॐ विजितेन्द्रजयाय नमः ॐ रामसुदीपसन्धात्रे नमः ॐ महिरामनमर्धनाय नमः ॐ स्फटिकाभाय नमः ॐ वागदीसाय नमः ॐ नवव्याकृतिपण्डिताय नमः ॐ चतुर्बाहवे नमः ॐ दीनबन्धवी नमः ॐ महात्मने नमः ॐ भक्तवत्सलाय नमः ॐ सञ्जीवनागाहात्री नमः ॐ सुचये नमः ॐ वाग्ने नमः ॐ दृढभ्रताय नमः ॐ कालनेमिप्रायनाय नमः ॐ हरिमर्कटमर्कटाय नमः ॐ दान्ताय नमः ॐ शान्ताय नमः ॐ प्रसन्नात्मने नमः ॐ शतकण्डमधापहृते नमः ॐ योगिने नमः ॐ रामकथानूय नमः ॐ सीतान्वणपण्डिताय नमः ॐ वज्रदंष्टाय नमः ॐ वज्रनखाय नमः ॐ रुद्रवीसमुद्भवाय नमः ॐ इन्द्रचित्वपिष्टा अमोकब्रह्मस्त्रविनिवारकाय नमः ॐ पार्थध्वजाग्रसंवासिनी नमः ॐ सरपञ्जरभेदकाय नमः ॐ दशबाहवे नमः ॐ लोकपूज्याय नमः ॐ जाम्बवत्रीतिवर्धनाय नमः ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः इति श्रीमद् आञ्जनेयास्तद अष्टोत्तरतनामावरिः सम्पूर्णम्